ज्यायांश्च पुरुषः पादोऽस्य विषवा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयित पुरुषः पादोऽस्येह भवत् पुनः ततो विखवं व्यकरामत्सासनानशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः संभृतं बृहदाज्यं पशुस्ताश्चक्रे वायव्यानारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूत ऋचः सामानि जदनीरे छन्दा गुंसि जदनीरे तस्माद्याजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केशो भजाततः गावो हजदनीरे तस्माज्जाता अजावयः तञ्जन्यम्बरे क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा